अपादानम् उत्तराणि कारकाणि बाधन्ते इति सिद्धान्तस्य विस्तरेण निरूपणं कारकपञ्चम्याः विभागः अर्थः इति नैयायिकानां मतं ततः नैयायिकमतनिराकरणं नैयायिकरीत्या वृक्षात् त्यजति इति प्रयोगवारणं

तन्मतनिराकरणपूर्वकं नागेशसिद्धान्तानुसारेणैव तत्र अपादानत्वं साधनीयम् इति च तत्र प्रस्तुतम् तदनन्तरं परस्परान्मेषामपसरतः इत्यत्र नागेशोक्तरीत्या एव अपादानत्वसाधने महाभाष्यं तथा

नैयायिकमतनिराकरणपूर्वकं अपादानत्व नाम अपादानत्वविषये नैयायिकानां यद् मतं वर्तते तन्मतनिराकरणपूर्वकं वैयाकरणमतं सिद्धान्तत्वेन स्थाप्यते अस्मिन् पाठे अपादानम् उत्तराणि कारकाणि बाधन्ते इत्यंशः विस्तरेण निरूपयिष्यते विभागः पञ्चम्यर्थः इति नैयायिकादीनां मतं तेषां समन्वयः तेषां मतस्य निराकरणञ्च एवं वृक्षात् त्यजति इति प्रयोगस्य नैयायिकरीत्या समर्थनं किन्तु सः प्रयोगः न

अत एव धनुषा विध्यतीत्यत्र अपादानसञ्ज्ञाम् बाधित्वा करणसञ्ज्ञेति भाष्योक्तं सङ्गच्छते शरनिःसरणम् प्रति अवधिभावोपगमेनैव व्यधने करणताभ्युपगमेन उभयोरपि निमित्तनिमित्तिभावेन स्थित्या युगपत् उभयविवक्षायाम् विप्रतिषेधोपपत्तेः एवमन्यत्रापि बोध्यम् कांस्यपात्र्याम् अन्नम् भुङ्क्ते इत्यस्य तत्र स्थितमन्नम् ततः उद्धृत्य भुङ्क्ते इत्यर्थः इति तत्राप्युभयविवक्षा इति नागेशोपाध्यायस्य पङ्क्तयः एतासां पङ्क्तीनां द्वारा अपादानमुत्तराणि उत्तराणिकारकाणि बाधन्ते इति सिद्धान्तः सुष्ठु निरूपितः पूर्वं प्रकृतधातोपात्तविभाग अनाश्रयत्वम् अपादानत्वम् इत्यपादानलक्षणमुक्तम् अत्र लक्षणे प्रकृतत्वं नाम तदर्थकत्वेन शब्दोपात्तत्वम् इति नार्थः किन्तु विवक्षितत्वमात्रं नाम धात्वन्तरार्थस्यापि अर्थात् अन्यः यो धातुः तस्य यः अर्थः तदर्थस्यापि प्रकृतधात्वर्थत्वेन स्वीकारः तद्भवति ವಿವಕ್ಷಿತುಕ್ಷ್ಟ ಅನಿರ್ಥ ಅೀಕ್ರಿಯೆ ಅತವ್ಯ ಇಂ ಪ್ರಯೋಗಿ ವಸ್ತು ಅರ್ಥ ಕ್ಕೆ ಧನುರ್ನತ ಶರಕ

शरद्वारा व्यधने धनुः करणञ्च एतावता एकस्यैव धनुषः अपादानताप्यस्ति एवं करणताप्यस्ति कथं शरन्निस्सरणे धनुः अवधिर्भवति शरद्वारा व्यधने तदेव धनुः करणं भवति अत्र इदानीं धनुषा विध्यति इत्यत्र करणत्वं साध्यते पूर्वोक्तरीत्या धनुषः अपादानत्वं करणत्वञ्च युगपत्प्राप्तम् अवधित्वाभावे करणत्वमेव न अत्र किञ्चित् विलोक्यता धनुषा विध्यति इत्युक्ते धनुषः करणत्वं तत्र दृश्यते तृतीया विभक्तिः श्रवणात् करणे तृतीया इति किन्तु इदं करणत्वं कथमागतम् इत्युक्ते अवधित्वं निमित्तीकृत्यैव करणत्वमागतं धनुषः अवधित्वाभावे तस्य करणत्वमेव न स्यात् अत्र दृष्टान्तः दीयते न हि दण्डादिना इव धनुषा विध्यति दण्डेन विध्यति दण्डेन ताडयति इति यथा तद्रीत्या धनुषा विध्यति इत्यत्र प्रयोगः न कुतः इत्युक्ते निस्सरतः शरस्य नाम निःसरन् धनुषः सकाशात् यः शरः तस्य अवधित्वम् अनुभूतं धनुस्तत्र करणम् एतावत् संज्ञाद्वयमत्र प्राप्तम् अपादानता करणता च तदानीं विप्रतिषेधे परं कार्यम् इति सूत्रानुसारेण परमेव भवति नाम भवतु कर्णतापि भवतु अपादानता अपि भवतु इत्युक्ते न आ कडारादेका संज्ञा इत ऊर्ध्वं कडारः कर्मधार इत्यतः प्राक् एकस्य एकैः संज्ञा ज्ञेया या परा अनवकाशा च इत्युक्तत्वात् अत्र परत्वात् करणत्वमेव भवति एतावता किं जातम् अपाययुक्तत्वाच्च अपादानता साधकतमत्वाच्च कर्णता च प्राप्त तदानीं धनुषा विध्यति इत्यत्र आकडारादेका संज्ञा इति रीत्या परत्वात् विप्रतिषेधे परसूत्रसाहाय्येन परत्वात् अत्र कर्णत्वे भवति वा अत एव वाक्यपदीये भर्तृहरिणा श्रीमता प्रोक्तं నుషా విధ్య వినాపాయ వివక్షయ యతో నాస్తి తస్మా తదుభయం సహి జాగృతి ఆలోచతా విద్యతీత సుస్పష్టం వర్తన ధనుషా విధ్యతిస్ ప్రయోగే అపాయ వివక్ష వినా ఇ అపాయ ീകൃത്യ കണത്വമേവസ് എം ജാതം അപായം കർണത്വം തസ് തദുഭയം സഹ തസ്മാ കാരണത്ത് ഉഭയമപ് യുഗപത് നമ്മ അപദാനം കർണവം എത്തുഭയം സഹതേവ പ്രാത് തരണസാത്തി तेन कर्णसंज्ञानमित्तिका तृतीया विभक्तिः प्रवर्तते इति श्रीमतः भर्तृहरेः आशयः न केवलं धनुषा विध्यतीत्यत्रैव व्यवस्था अन्यत्रापि शक्तिद्वयसम्भवः यत्र यत्र अस्ति तत्र सर्वत्रापि विप्रतिषेधस्य आश्रयणम् कर्तव्यम् यथा कांस्यपात्र्याम् अन्नं भुङ्क्ते इति प्रयोगः अत्र भुङ्क्ते इत्युक्ते भुजधातोः भोजनं मात्रं नार्थः किं तर्हि उद्धरणान्तर्भावेण भुजधातोः अन्नस्य अदनम् अतः भक्षणे अन्नस्य भक्ष एतावत् न केवलं भक्षणम् अर्थः किन्तु उद्धरणान्तर्भावेण अन्नस्य अदनम् अर्थः अत एव कांस्यपा पुत्र्याः पात्री इति ईकारान्तस्त्रीलिङ्गशब्दः ततः अन्नमुद्धृत्य भुज्यते इति लोक्यव्यवहारः कांस्यपात्र्याम् अन्नं भुङ्क्ते इत्युक्ते कांस्यपात्र्याः अन्नमुद्धृत्य भुज्यते इति एवञ्च अपादानता आधारत्वादधिकरणता च प्राप्ता पूर्वं किमुक्तम् धनुषा विद्यते इत्यत्र अपादानता एवं साधकतमत्वात् करणता च प्राप्ता इति तद्वदत्रापि कांस्यपात्र्यामन्नं भुङ्क्ते इति प्रयोगेपि अपादानता प्राप्ता आधारत्वादधिकरणता च प्राप्ता तत्र पूर्वोक्तया अवधित्वाभावे अधिकरणत्वमेव न पूर्वं धनुषा विद्यते इत्यादौ इत्युक्तं भर्तृहरिणा अतः न केवलं धनुषा विद्यति इत्यत्रैव अत्रापि कांस्यपात्रावन्नं भुङ्क्ते इत्यत्रापि अधिकरणत्वं प्राप्तम् इत्युक्ते अधिकरणत्वस्य निमित्तं भवति अवधित्वम् अपादानत्वम् अतः अवधित्वाभावे अर्थात् अपादानत्वाभावे अधिकरणत्वं अधिकरणत्वन्नेव एतावत् यदा उभयं प्राप्तं तदानीं परत्वात् अधिकरणता भवति कांस्यपात्र्याः यदा अधिकरणत्वं ತಾನು ಸಪ್ತಮ್ಯಕರಣಸೂತ್ರೇ ಅಧಿಕರಣಸ್ಯಾ ನಿತ್ತ ಸಪ್ತಮೀ ವಿಭಕ್ತಿ ತವರ್ತತೆಮೇ ಅನ್ಯಾ ಉದಾಹರಣೆ ವರ್ತನೆ ಅಪಾಯುಕ್ತವಾಧ ವಿಭಾಗನುಕೂಲವ್ಯಾಪಾರಾಕೂಲವ್ಯಾಪಾರಾಕೋ ಸ್ವೀಕ್ರಿಯೆ ಪೂರ್ಮುಕ್ತ धात्वन्तरान्ता धात्वन्तरार्थान्तर्भावेण इति अतः केवलं दोग्धी इत्युक्ते दोग्धात्वर्थः विभागानुकूलव्यापारः इत्येव न किन्तु विभागानुकूलव्यापारानुकूलव्यापारार्थकत्वं धातोः स्वीक्रियते तेन कर्तृनिष्ठव्यापारजन्यफलाश्रयत्वात् कर्मत्वं प्राप्नोति गोः एवं विभागनिरूपित अवधित्वविवक्षावशात् अपादानतापि प्राप्ता तदानीं किं कर्तव्यं परत्वात् कर्मसंज्ञा तन्निमित्तगा द्वितीया च अत्रापि इदं न विस्मर्तव्यं कर्मसंज्ञा अत्र प्राप्ता इत्युक्ते कर्मसंज्ञायाः निमित्तम् अपादानतैव एतत् त्रिष्वपि स्थलेषु धनुषा विद्यते इत्यत्र धनुषः कर्णत्वमस्ति इत्युक्ते तत् करणत्वम् अपादानत्वमूलिका एवं कांस्यपात्र्यामन्नं भुङ्क्ते इत्यत्र कांस्यपात्र्या अधिकरणत्वमस्ति इत्युक्ते तत् अधिकरणत्वम् अपादानमूलकमेव एवं गान्धोग्विपयः इत्यत्र गोः यत् कर्मत्वं तदपि अपादानमूलकमेव इत्येवं रीत्या अत्र सर्वत्रापि अपादानम् उत्तराणि कारकाणि बाधन्तेत नियमानुसारेण धनुषा विध्यति इत्यत्र अपादानतां बाधित्वा करणसंज्ञ कांस्यपात्र्यामन्नम् भुङ्क्ते इत्यत्र अपादानतां बाधित्वा अधिकरणसंज्ञ गान्धोऽध्यपयः इत्यत्र अपादानतां बाधित्वा कर्मसंज्ञ एवं तत्तत्संज्ञानिमित्तिकाः तास्ताः विभक्तयश्च प्रवर्तन्ते इत्येवं रीत्या अपा तत्र एतावता विवक्षातः कारकाणि भवन्ति इति एवमेव तत्र विभक्तीनां व्यवस्थायां परत्वा व्यवस्था कर्तव्या अपादान् उत्तराणि कारकाणि बाधन्ते इति च नियमः अत्र स्वीकृतः विस्तरेण प्रतिपादितः एवं स्थिते अत्र एतावत् अयं प्रघटकः समाप्तः एवं स्थितिः इदानीम् अत्र शङ्का अस्ति श्रीमता श्रीमताभट्टोदीक्षितेन वैयाकरणमतोन्मज्जनम् इति नाम्ना कश्चन ग्रन्थः प्रणीतः तत्र चतुस्सप्ततिः कारिकाः सन्ति एतासां कारिकाणाम् उपरि श्रीमता कौण्डभट्टेन व्याकरणभूषणम् इति भूषणसारः इति च द्वौ ग्रन्थौ लिखितौ तत्र वैयाकरणभूषणसारे सुवर्थविचारे अयं श्लोकः अस्ति इयं कारिका अस्ति यथा आश्रयोऽवधिरुद्देश्यसम्बन्धशक्तिरेव वा यथा यथं विभक्त्यर्थः सुपाङ्कर्मेति भाष्यतः अत्र आश्रयः अवधिः उद्देश्यः सम्बन्धः शक्तिः इति यथा यथं विभक्ति अर्थाः सुपां कर्मे इति भाष्यत इति सुपाम् कर्मार्यो प्रत्यर्था संज्ञा च एव तथातिगाम् इति बहुशो बहुचने सूत्रे भाष्यम भवत् समप्रति पंचम् इ विभक्ति अर्थकः अवधि पंचम्यर्थः इति इतः कारिकातः लभ्यते किन्तु नागेश मते तो अपादानशक्तिमत्वं पञ्चम्यर्थः इत्युच्यते एतावता प्राचीनकारिकार्थस्य विरुद्धतया इदं मतं वर्तते किल एतावता कारिकया सह विरोधः अस्ति इति शङ्कः तदानीम् उक्तं भोः अपादानत्वशक्त्याश्रयः एव अवधिः इत्युच्यते अवधिर्नाम न कश्चिदयम् आकाशादागतः किन्तु अपादानत्वशक्त्याश्रयः एव अवधिः अतः न दोषः इति या शङ्का तस्याः वारणं कृतम् एवं स्थिते नैयायिकमतरीत्या तारकपञ्चम्याः अर्थः कः इति चेत् तत्र शब्दशक्तिप्रकाशिकायाम् इयं कारिका वर्तते यथा क्रिया धर्मिणिय स्वार्थ पंचम्य विग्रहस्तथा अनुभवह कारकंत अपादान संज्ञकम् इति यदा तोपस्थाप्य यादुषार्थ धर्मिकानवय बोधप्रकारः यहा पंचम्यर्थः सः तद्धातोपस्थाप्य तादृशक्रियायाम् अपादानम् इति अपादानलक्षणं ते वदन्ति धातोपस्थाप्य पतनेन वृक्षापर्णम् पतति इत्यत्र धातुना उपस्थाप्यम् यत् पतनम् तस्मिन् पतने विभागः स्वानुकूलसम्बन्धेन प्रकारः भवति एतावता पञ्चमे पञ्चमीविभक्त्यर्थः कुत्र वृक्षात् पर्णं पतति इत्यादिषु स्थलेषु पञ्चमीविभक्त्यर्थः यः विभागः अयं विभागरूपः अर्थः स्वानुकूलत्वसम्बन्धेन तत्र धातु पतने प्रकारः भवति अतः तदेव अपादानत्वम् एवञ्च विभागः पञ्चम्यर्थः इति नैयायिकानां सिद्धान्तः अत्र यत्तु विभागः पञ्चम्यर्थः आश्रयत्वं प्रकृतिप्रत्ययार्थयोः संसर्गः विभागस्य जन्यजनकभावेन धात्वर्थे अन्वयः यद्वा विभागः आश्रयश्च पञ्चम्यर्थः इति तन्ना नाम अत्र मतद्वयं वर्तते

ಕೌಂಡಟ್ಟ ಆಶಯ ತದಭಯೋತ್ರ ನಿರಾಕ್ರಿಯೆ ನ ಕೇವಲ ನೈಯಿಕತ ನಿರಕ್ರಿಯೆ ಕೌಂಡ್ರಿ ತನ್ನ ವೃಕ್ಷಾಪನಕ ಬೋಧನ್ ಭವಾ ಅವರಣೆ ದಾಸ್ತೆ ವೃಕ್ಷಾತ್ ವಿಭಜೆ ಇದೌ ವಿಭಾಗ ಬೋಧವೃತ್ಯಪತ್ತೇಯಸ್ तत्र अपादान सेव पंचम्यर्थत्वे वृक्षाद विभजते इत्यादौ विभागस्य बोध आवृत्यापत्तेश्च तत्र अपादान सेव पंचम्यर्थत्वे किम अर्धजरतीयेन आद्ये प्रकृत्यर्थ विभक्त्यर्थयोः तत् क्लिप्तस्य अभेदान्वयस्य त्यागापत्तिश्च इति लघुमञ्जूषायां याः पङ्क्तयः इदानीम् उक्ताः एतासां पङ्क्तीनां सारः कः इत्युक्ते नैयायिकैः अपादानलक्षणं यदुच्यते यच्च विभागः आश्रयस्य पञ्चम्यर्थ इति यदुच्यते कौण्डभट्टेन तदुभयं निराकरिष्यते वृक्षापादानकः पतनानुकूलः व्यापारः इत्येव वैयाकरणानाम् अनुभवः नाम नैयायिकानां मते वृक्ष अपादानकः इति नास्ति किं तर्हि वृक्षविभागः पञ्चम्यर्थे इत्युक्तं नाम वृक्षविभागकः इति स्यात् अतः तेषाम् अनुभवः तथा तिष्ठतु

पञ्चम्याः विभागार्थकत्वं तन्मते सिद्धम् धातोर्पि विभागार्थकत्वे विभागद्वयविषयबोधापत्तिः नाम इदानीं क्लेशः कः इत्युक्ते भोः नयायिकाः वृक्षात् पर्णं पतति इत्यत्र भवन्तः वदन्ति पञ्चम्याः विभागः अर्थः भवतु तर्हि वृक्षाद् विभजते इत्यत्र पञ्चमी श्रूयते विपूर्वकभजधातुरपि श्रूयते तर्हि विभजते इति सुष्ठु तत्र स्पष्टं श्रूयते इति हेतोः विपूर्वकभजधातोरपि विभागः इत्यर्थः एवं पञ्चम्याः विभागः इत्यर्थः भवद्भिरुच्यते एव यदि तथा उच्यते चेत् विभागद्वयविषयकबोधापत्तिः एवं रीत उक्ता न प्रयोग नम विभजते इतन विभाग रूपे अर्थे सिद्धे सति पंचम्या प्रयोग न सैद अथवा बोधुक्तरीत पंचाम्या विभाग रूपे अर्थे सिद्धे सति विभजते धा प्रयोग न सैद ते कदाचि एवं वदेयुः धाथता अनवच्छेदक विभाग पंचम्यर्थ पतत्यादिसमभिव्यव्याहारे भवति भोः वृक्षात्पर्णं पतति इत्यादिषु स्थलेषु तु पतधातुना विभागः नोच्यते इति हेतोः धात्वर्थताव अनवच्छेदकविभागः पञ्चम्या तत्र उच्यते विभजते इत्यत्र तु विभागस्य धात्वर्थतावच्छेदकतया न तत्र पञ्चम्याः शक्तिः नाम द्वेधा एते कल्पयन्ति कथम् इत्युक्ते यत्र विपूर्कभजधातुः स्वीक्रियते तत्र धातोरेव विभागः अर्थः यत्र विपूर तु विपूर्कभजधातुः न श्रु वृक्षात् पर्णं पतति इत्यत्र तत्र पञ्चम्याः नाम एकत्र तु पञ्चम्याः अर्थः विभागः अपरत्र तु सः पञ्चम्याः अर्थः नास्ति धातोरर्थः इत्येवं रीत्या ते वदन्ति अतः न दोषः इति ते वदेयुः किन्तु अर्धजरतीयत्वात् न न्याय्यम् किमिदम् अर्धजरतीयम् इत्युक्ते अत्र प्रसङ्गात् अर्धजरतीयस्वरूपम् वर्ण्यते अणयोरणार्षयोर्गुरूपोत्तमयोश्च गोत्रे इति श्यङ् प्रत्यविधायकसूत्रमिदम् अत्र भाष्ये अयं न्यायः प्रस्तुतः तत्र काचन पङ्क्तिः वर्तते न चेदानीम् अर्धजरतीयं लभ्यं वृद्धिर्मम भविष्यति स्वरो न इति नाम पूर्वपक्षिणः अत्र प्रसङ्गः कः इति इदानीं विस्तरभयाद् विरम्यते पूर्वपक्षी वदति वृद्धिः भविष्यति स्वरस्तु न भविष्यति इति न वृद्धिरङ्गीकृता चेत् स्वरोऽपि अङ्गीकर्तव्य एव इति तद्यथा अर्धं जरत्याः कामयते अर्धं न इति भाष्यकारैः उक्तम् एतावत् भाष्यकाराणाम् अत्र पङ्क्तित्रयं कथमित्युक्ते न चेदानीम् अर्धजरतीयं लभ्यं वृद्धिर्मम भविष्यति स्वरो नेति तद्यथा अर्धम जरत्या कामयत अर्धन्ना इति तैः उक्तम् अत्र कैयटः समासाच्च तद्विषयात् इति सूत्रेण अर्धजरति इति शब्दात् छ प्रत्ययः प्रवर्तते तेन छ स्थाने आयनेयीनीय पडगजगां प्रत्ययादेन सूत्रेण ई आदेशे सति अर्धजरतीयम् इति लभ्यते स वदति मुखं न कामयन्ते अङ्गान्तरन्तु कामयन्ते इति अतः पतत्यादियोगे तु विभागः पञ्चम्यर्थः विभजते इत्यत्र तु अपादानं पञ्चम्यर्थः इति यदुक्तं नैयायकैः तत् अर्धजरती इव अर्धजरतीयम् अर्धजरति तर्विग्रहः भवति अर्धजरति इव अर्धजरतीयं अर्धजरती अर्धजरती नाम स्वीक्रियते चेत् उभयत्रापि स्वीक्रियता न तु पतत्यादियोगे तु पञ्चम्यर्थः विभागः विभजते इत्यत्र तु अपादानं पञ्चम्यर्थ इति अर्धचरतीयमेव इति नागेशोपाध्यायस्य आशयः अनन्तरं वृक्षात् पर्णं पतति इत्यत्र समन्वयः क्रियते अपादानसंज्ञः वृक्षात् पर्णं पतति पतेः विभागजन्यसंयोगः अर्थः तत्र विभागे पञ्चम्यर्थः विशेषणं प्रकृत्यर्थश्च प्रत्ययार्थे अन्वेति वृक्षरूप अपादानकविभागेत्यादिरीत्या बोधः वस्तुतः अपादानीयपर्णकर्तृकं पतनम् इति बोधः भूमिं पर्णं पतति अत्र विभागजन्यसंयोगानुकूलः व्यापारः धात्वर्थः विभागश्च फलतावच्छेदकः इत्येवं रीत्या वृक्षात्पर्णं पतति इत्यत्र नागेशोपाध्यायेन समन्वयः कृतः एवमाश्रयः भवति पतलुगतौ इति धातोः विभागजन्य अधोदेशसंयोगः अर्थः अस्पिन अर्थे अयं धातुः अकर्मकः कुत्र वृक्षा पर्णम् पतति इत्यत्रयः पतुलगतो विद धातुः श्रोयते तत्र विभागजन्य अधोदेश संयोगार्थ इदात्रा कर्मकः धातु तत्र इत्युक्ते मूले तत्र इत्युक्ते विभाग संयोगो मध्ये विभाग विभागे पंचम्यर्थ विशेषणम् भवति धात्वर्थः विभागः प्रत्ययार्थे अन्वेति तथा च एवं बोधा भवति अस्माकं मते पर्णकर्तृकः वृक्षापादानक विभागजन्य अधोदेश संयोगः इति अथवा द्वितीय विभक्त्यर्थ विचारे अवसरे मंजूषा में उक्त किमिति तत्र यथा उक्तम् अपादानीयपर्णकर्तृकं पतनम् एवं रीत्या तत्रापि अपादानीयपर्णकर्तृकं पतनं नाम द्वितीयाभक्त्यर्थविचार अवसरे अनया रीत्या समन्वयः तत्र कृतः वर्तते कर्मकं पतनम् तद्वत् एवं स्थिते वृक्षात् भूमिं पर्णं पतति इत्यत्र तु पदधात्रे वर्तते किन्तु ಅಯಂ ಧಾತು ಸಕರ್ಮಕ ಎ ಪದಲ್ ಗತಾ ಅಕರ್ಮಕೋತಿ ಸಕರ್ಮಕೋತಿ ಕೇವಲ ವೃಕ್ಷಾತ್ ಪರ್ಣ ಪತತಿ ಪ್ರಯೋಗ ಅಕರ್ಮಕ ವೃಕ್ಷಾತ್ ಭೂಮಿ ಪರ್ಣ ಪತತಿ ಸಕರ್ಮಕ ನಾಗೇಶೋಪಾಧ್ಯ ಆಶಯ ಇವ ಸ್ಥಿತೆ ನೈಯಿಕೃ ವೃಕ್ಷಾತ್್ಯಜತಿ ಪ್ರಯೋಗವರ ಕಂಚನ ಉಪಾಯ ಪ್ರದರ್ಶಯ ಸಹ ಉಪಾಯೋಪಾಧ್ಯ ನಿರಕ್ರಿಯತ್ತಜತಿ ಪ್ರಯೋಗ ಉಭಯರೇಷ್ಟು ಪ್ರಯೋಗವಾಯಕೋಕ್ತರೀತ್ಯ ನೃಕ್ಷ್ ತಜತಿ ಇದು విభాగాకూల కర్మత్వమేవ వృక్షాత్ ఫలం త్యజతి సంయోగానుకూలో వ్యాపార అర్థ స్పందే విభాగ అర్థి వృక్షే చలతేస్తు आसनाचलितः इति प्रयोगात् अस्त्येव विभागार्थकत्वम् वृक्षात् विभजते इत्यादौ विभागजन्यपूर्वदेशसंयोगनाशः अर्थः इति नागेशोपाध्यायस्य पङ्क्तेः वृक्षम् त्यजतीत्यादौ विभागानुकूलव्यापारः अर्थः इति कर्मत्वमेव

വിഭാഗജന്യപൂർവ്വ സംയോഗശോ അഥവാ പക്തയു പൂർം മയ പഠിത പുനരപ്തി പഠിത അഗ്രെ എം പവരണം ദീയത്തെ തത്രം പമരണക്കർത്തം വൃക്ഷാത് തജത്തി പ്രയോവാറണ നൈയാരി വരുന്ന കഥം फलावच्छिन्नव्यापारः धात्वर्थः इति मते पञ्चम्यर्थविभागजनकत्वान्वयबोधे धातुजन्यविभागरूप फलानवच्छिन्नव्यापारोपस्थितिर्हेतुः तादृश अवधिमत्वान्वये च धातुजन्यविभागमुख्यविशेषकोपस्थितिर्हेतुः अनया रीत्या नाम एवं रीत्या कार्यकारणभावस्वीकारेण वृक्षात् त्यजति इति प्रयोगः नैव किन्तु वृक्षं त्यजति इत्येव प्रयोगः भवति इति तेषां प्रतिपादनं किन्तु तादृशप्रतिपादनस्य स्वीकारे गौरवं भवति अतः नाम तैः फलावच्छिन्नव्यापारः धात्वर्थ इति मते पञ्चम्यर्थविभागजनकत्वान्वयबोधे धातुजन्यविभागरूपफलानवच्छिन्नव्यापारोपस्थितिर्हेतुः तादृशावधिमत्वान्वये च धातुर्जन्यविभागमुख्यविशेषकोपस्थितिर्हेतुः इत्येवं रीत्या महतः कार्यकारणभावस्य स्वीकारापेक्षया लाघवं वर्तते वैयाकरणानां मते अतः विभागानुकूलः व्यधिकरणव्यापारः धात्वर्थः तथा च अपादानत्वं प्राप्तं स्यात् किन्तु अपादानापेक्षया परत्वात् कर्मसंज्ञा पश्यन्तु तेषां मते तु नाम नैयायिकानां मते तु विस्तरेण कार्यकारणभावः वक्तव्यः अस्ति किन्तु लघुना उपायन यथा विप्रतिषेधे परं कार्यं परत्वात् कर्मसंज्ञा यदा संज्ञा भवति तां संज्ञान्निमित्तीकुर्ती विभक्ति हेतोः द्वितीया विभक्तिरेव तत्र भवति न तु पञ्चमी एवं स्थिते शब्दशक्तिप्रकाशिकाकाराः एवं वदन्ति यथा यत्तु तरुम त्यजति चत्र विभाग धात्वर्थ क्रियाजन्य विभाग आश्रय अपादान धात्वर्थतावच्छेद की भूत फल कर्मत्वी कर्मत्व पर बोधिका द्वितीय नतु तो पंचमी तथा साकांक्षा अपादान संप्रदान कर्णाधार कर्मणाम कर्तुश्चोभयसम्प्राप्तौ परमेव प्रवर्तते इत्यनुशासनात् तच्चिन्त्यम् इति नाम मन्ये प्रायः यत्तु इत्यारभ्य इत्यनुशासनात् इति तावत्पर्यन्तं वैयाकरणानां मतं स्वीकृत्य तत् खण्डनार्थं तेषां ग्रन्थः प्रवृत्तः इति तच्चिन्त्यम् नाम एवं रीत्या यत्तु वदन्ति यत् इत्युक्ते प्रायः तेषां मनसि वैयाकरणाः एव स्युः तच्चिन्त्यं नाम एवं रीत्या अत्र तरुं त्यजति इत्यत्र विभागः धात्वर्थः क्रियाजन्यविभागत्वेन अपादानत्वं मिव धात्वर्थतावच्छेदकीभूतफलत्वेन कर्मत्वोपि उभयं प्राप्तं कर्मत्वस्य परत्वात् तस्य बोधिका द्वितीयैव वा न तु पञ्चमी तथैव साकाङ्क्षत्वात् इत्यादयः पङ्क्तयः नाम अयमाशयः वैयाकरणानामेव भवति अनन्तरं तच्चिन्त्यम् इत्युक्तम् एवं रीत्या ते वदन्ति वैयाकरणः तच्चिन्त्यम् इति अत्र चिन्त्यत्वं कथम् इत्युक्ते कृष्णकान्तटीकायां ते एवं वदन्ति शब्दशक्तिप्रकाशकायाः टीका कृष्णकान्तटीका त्यजेः स्पन्दमात् े लक्षणस्थले तरोः त्यजतीत्यापत्तिः एवम् रुक्षात् आरुह्यपततीति वारणाय आहूय दीयते तादृश्य नियमस्य व्यभिचरितत्वं इति चिन्ता बीजम् इति प्रोक्तम प्रोक्तम् कृष्णकान्तटीकाय तदिदानीम् निराकरिष्यते मतानुसारेण

अपादानम् उत्तराणिकारकाणि बाधन्ते इति मुनित्रय अनुगृहीतोऽयं नियमः वैयाकरणानां कृते अपादानम् उत्तराणि कारकाणि बाधन्ते इति अतः वृक्षात् त्यजति इति प्रयोगः भवति वा नो चेत् वृक्षं त्यजति इति प्रयोगः भवति वा इत्युक्ते अपादानसंज्ञापेक्षया परत्वात् कर्मसंज्ञायाः स्वीकारेण द्वित भक्ति अतरा कारकांती मुनि कुर्ते अगृहता अतः नैयायक साध्वी वृक्षा फल त्यजतिभाग से धात्वर्थतावच्छेदकतया पंचम विभागबोध अनापत्ति वृक्षास्पंदते प्रयोग है न वृक्षात् स्पन्दते इति प्रयोगं ते दर्शयन्ति न अत्र धातुः न विभागार्थकः भवतां मते कदा पञ्चमी स्यात् विभागार्थगत् किन्तु वृक्षात् स्पन्दति इत्यत्र विभागार्थकः न अतः अपादानस्य अत्र प्रसङ्ग एव नास्ति वृक्षे स्पन्दते इति अधिकरणसंज्ञा तन्निमित्तका सप्तमविभक्तिः आसनाचलितः इति प्रयोगः लोके अस्ति इति हेतोः तत्र चलधातुः विभागार्थकः कुतः नाम अप पञ्चमी तत्र श्रूयते अर्थे पञ्चमी अपादाने पञ्चमी अपादाने पञ्चमी इत्युक्ते किं चलधात् विभागार्थको वा विभागार्थक एव कुतः इत्युक्ते महद्भिः अयं प्रयोगः कृतः आसनात् चलितः इति अतः अत्र चलधातुविभागार्थकः वृक्षात् विभजते इत्यत्र विभागजन्य पूर्वदेशसंयोगनाशः धात्वर्थ इति हेतोः अत्र अपादानत्वं सिद्ध्यति अनया रीत्या अस्मिन् पाठे विचारिताः अंशाः एवं सन्ति आदौ प्रस्तावनाय पूर्वतने पाठे नागेशोक्तम् अपादानलक्षणं प्रस्तुतम् उपोद्घाते अस्मिन् पाठे विचार्यमाणानाम् अंशानां स्थूलतः सूचना विहिता अपादानं अपादानम् उत्तराणि कारकाणि बाधन्ते इति नियमः सदृष्टान्तं विस्तरेण विचारितः ततः पश्चात् नैयायिकरीत्या पञ्चम्यर्थप्रतिपादनं तन्निराकरणञ्च प्रस्तुतम् एवं वृक्षात् त्यजति इति प्रयोगस्य समर्थनङ्कृतं जगदीशतर्कालङ्कारैः किन्तु तेषां मतम् निराकृतं वृक्षात् स्पन्दते इति प्रयोगः न किन्तु सप्तम्येव वृक्षे स्पन्दते इति आसराच्चलितः इत्यत्र तु पञ्चम्यन्तप्रयोगात् धातोः विभागार्थकत्वम् अङ्गीकर्तव्यमेव इति वृक्षात् विभजति इत्यत्र विभागजन्यपूर्वदेशसंयोगनाशः धात्वर्थ इति हेतोः तत्र अपादानसंज्ञा प्रवर्तते एव ఇతేవం రీత్య నయ్యైకానాం మత నిరాకరణ పూర్వకం వయ్యాకరణ మత రీత్య అత్ర అపాదాన సంజ్ఞా ਵਿਚార కుర్తః ఇతి శం